वयं पाकिस्तानिनः न स्मः, वयं दुर्बलाः न स्मः, वयं वञ्चकाः न स्मः, ते न सन्ति, ताः न सन्ति, तानि न सन्ति, ते वृद्धाः न सन्ति, ते मूर्खाः न सन्ति, ते निर्दोषाः न सन्ति, ताः सामान्याः युवत्यः न सन्ति, ताः नृत्याङ्गनाः न सन्ति, ताः अशिक्षिताः न सन्ति, तानि फलानि मधुराणि न सन्ति, तानि पुस्तकानि भवतः न सन्ति, तानि वस्त्राणि मम न सन्ति, एवमेव सरलवाक्यानाम् अभ्यासं कुर्वन्तु। जयतु संस्कृतं, जयतु भारतम्।